वाचस्पतये पवस्ववृष्णो अग्गोषुभियाङ्गभस्तिपूतः देवो देवेभ्यः पवस्वजेखां भागोऽसि मधुमतीर्न इखस्क्रेधिजत्ते सोमादाभ्यन्नामजाग्रेवि तस्मै ते सोम सोमाय स्वाहा स्वाहोर्वन्तरिक्षमन्वे मिस्वाङ्क्रेतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्तवाष्टु स्वाहा तवा सुभवसूर्जाय देवेभ्यस्तवा मरीचिपेभ्यो देवाग्गुंशोजस्मैत्वेडे तत्सत्यमुपरिप्रुता भङ्गे न हतोऽसौ फट्प्राणायत्वा व्यानायत्वा उपायामगृहीतोऽस्यन्तर्जच्छ माघवन् पाहि सोमां ऊर्खियराय एखो जजसव अन्तस्ते द्या वा पृथिवी दधाम्यन्तर्दधाम्युर्वन्तरिक्षं सजूर्देवेभिरवरैः परैश्चान्तर्जामे मघवन्मादयसव स्वाङ्क्रेतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मानस्तवाष्टु स्वाहा त्वा सुभावसूर्जाय देवेभ्यस्तवा मरीचिपेभ्य उदानायत्वा आवायो भूखशुचिपा उपनः सहस्रन्ते नियुतो विश्ववार उपोते अन्धो मद्यमयामिजस्य देवदधिखे पूर्वपेयां वायवेत्वा इन्द्रवायु इमे सुता उपपरायोभिरागतां इन्दवो वामुशान्तिः उपायामगृहीतो वायव इन्द्रवायुभ्यान्तवैखते जोनिः सजोखोभ्यान्तवा अयं वां मित्रावरुणा सुतः सोम अरितावृधा ममे दिहश्रुतगुंहवां उपायामगृहीतोऽसि मित्रावरुणाभ्यान्तवा रायावयगुंससवागुंसो मदे महव्येन देवा जवसेन गावः तान्धेनो मित्रावरुणा जुवान्नो विश्वाः धत्तमनपस्फुरन्ति मेघतेजो निररितायुभ्यान्तवा जावाङ्कषा मधुमत्यश्विना सुनृतावती तया जज्ञां मिमिक्षतां उपायामगृहीतोऽस्यश्विभ्यान्तवैखते जो निर्माध्वीभ्यान्तवा तां रत्नथा पूर्वथा विषवथे माथा ज्येष्ठतातिं बर्हि खादग्गुसवर्विदां प्रतीचीनं ब्रजानन्दोहसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे। उपयामगृहीतोऽसि वैखते जो निर्वीरतां पाह्यपमृष्टाः षण्डो देवास्तवा शुक्रपाः प्रणयन्तवनाधृष्टासि सुवीरो वीरान् प्रजनयन् परिजभिरायसपोखेण जजमानं सञ्जगमानो दिवा पृथिव्या शुक्राः शुक्राशोचिखा निरस्ताः षण्डाः शुक्रस्याधिष्ठानमसि अच्छिन्नस्य ते देवासोमसुवीर्जस्य रायसपोखस्य ददिताराहस्याम सा प्रथमा संस्कृतिर्विषववारा सप्रथमो वरुणो मित्रो अग्निः सप्रथमो बृहस्पतिश्चिकितवांस्तस्मा इन्द्राय सुतमा जुहोत स्वाहा त्र्यम्बन्तु होत्रामथवो जाः सुप्रीताः सुहूता जत्स्वाहाय डग्नीता अयं वेनश्चोदायत प्रश्ने गर्भाज्यो त्रिजरायूराजसो विमाने इमामपाग्मुसङ्गमे सूर्जस्याशिषोन्नविपरामतिभिरिहन्ति उपयामगृहीतोऽसि मर्कायत्वा मानो न जेकुहवने खुतिगमां विपाशचिया वनुथोद्रवन्ता आयाः षर्जाभिस्तु विनृम्णो अस्या श्रीणीतादिशाङ्गभस्तावेखते जोनिः प्रजाः पाह्यपमृष्टो मर्को देवास्तवा मन्थिपाः प्रणयन्तवनाधृष्टासि सुप्रजाः प्रजाः प्रजनयन् परिजभिरायसपोखेण जजमानं सञ्जगमानो दिवा पृथिव्या मन्थि मन्थिशोचिखा निरस्तो मर्को मन्थिनोऽधिष्ठानमसि जे देवासो दिव्येकादशस्थ पृथिव्या मध्येकादशस्थ अप्सुक्षितो महिनैकादशस्थ ते देवासो जज्ञामिमञ्जुखध्वाम् उपयामगृहीतोऽस्याग्रयणोऽसि स्वाग्रयणः पाहि जज्ञां पाहि जज्ञापतिं विष्णुस्तवामिन्द्रियेण पातु विष्णुन्तवां पाह्यभिसवनानि पाहि सोमः पावते सोमः पावते समय ब्रह्मणे समय क्षतराया समय सुन्नवते जजमानाय पवत इख ऊर्जे पवतेभ्य ओषधीभ्यः पवते द्यावा पृथिवीभ्यां पवते सुभूताय पवते विश्वेभ्यस्तवा देवेभ्य एखतेजो निर्विश्वेभ्यस्तवा देवेभ्यः। उपायामगृहीतोऽसीन्द्राय तवा बृहद्वाते वायसवात उक्थाभ्यं गृह्णामि जत्त इन्द्र बृहद्वायस्तस्मै तवा विष्णावे तवैहाते जो निरुक्थेभ्यस्तवा देवेभ्यस्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामि मित्रा वरुणाभ्यान्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामीन्द्राय तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामीन्द्राग्निभ्यान्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामीन्द्रा वरुणाभ्यान्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामीन्द्रा बृहस्पतिभ्यान्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामीन्द्रा विष्णुभ्यान्तवा देवाभ्यञ्जन्यस्यायुखे गृह्णामि मूर्धानन्दिवो आरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगो साम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः उपयामगृहीतो सिद्ध्रुवो सिद्ध्रुवक्षितर्ध्रुवाणान् ध्रुवतमोच्युतानामच्युतम एखतेजो निर्वैश्वानरायतवा ध्रुवान् ध्रुवेण मनसा वाचा सोममवनयामि अथा न इन्द्र इद्विषो सपत्नाः समनसस्करत जस्ते दर्पसस्कन्दति जस्ते अग्गुंशुर्ग्रावच्युतोऽधिखणयोरुपस्थात अध्वर्जोर्वा परिवाजाः पवित्रात्तान्ते जुहोमि मनसा वखट्कृतग्गुसवाः देवानामुत्क्रमणमसि प्राणाय मे वर्चोदा वर्चसे पावसव्यानाय मे वर्चोदा वर्चसे पावसवोदानाय मे वर्चोदा वर्चसे पावसववाचे मे वर्चोदा वर्चसे पावसवक्रतुरक्षाभ्यां मे वर्चोदा वर्चसे पावसवश्रोत्राय मे वर्चोदा वर्चसे पावसवचक्षुर्भ्यां मे वर्चोदासौ वर्चसे पावेथा मात्मने मे वर्चोदा वर्चसे पावसवौजासे मे वर्चोदा वर्चसे पावसवायुखे मे वर्चोदा वर्चसे पावसवविषवाभ्यो मे पराजाभ्यो वर्चोदासौ वर्चसे पावेथाम् कोऽसि कतमोऽसि कस्यासि को नामासि जस्या ते नामामन्महि जन्तवासु मे नातीतृपाम भूर्भुवः स्वः सुप्रजाः प्रजाभिः स्याग्गुसुवीरोग्वीरैः सुपोखः पोखैः उपायामगृहीतोऽसि माधवेत्तवोपायामगृहीतोऽसि माधवायतवोपायामगृहीतो। गृहीतोऽसि शुक्रायतवोपायामगृहीतोऽसि शुचायेतवोपायामगृहीतोऽसि नाभसेतवोपायामगृहीतोऽसि नाभस्यायतवोपायामगृहीतोऽसि खेतवोपायामगृहीतोऽसि ऊर्जेतवोपायामगृहीतोऽसि सहसेतवोपायामगृहीतोऽसि साहस्यायतवोपायामगृहीतोऽसि तापसेतवोपायामगृहीतोऽसि तापस्यायतवोपायामगृहीतोऽसि यज्ञहाससपातायेतवा इन्द्राग्नि आगतग्गुंसुताङ्गीर्भिर्नभोवरेण्याम् अस्य पातन्धियेखिता उपायामगृहीतोऽसीन्द्राग्निभ्यान्तवैखते जोनिरिन्द्राग्निभ्यान्तवा आघाजे अग्निमिन्धते स्त्रीणन्ति बर्हिरानुखक जेखामिन्द्रो जुवा सखा उपायामगृहीतोऽस्यग्नीन्द्राभियान्तवैखते जोनिरग्नीन्द्राभियान्तवा ओमासश्च रेखाणि हृतो विश्वे देवास आगत दाशवाग्गुंसो दाशुखाः सुताम् उपायामगृहीतोऽसि विश्वेभ्यस्तवा देवेभ्य खाते जो निर्विश्वेभ्यस्तवा देवेभ्यः विश्वे देवास आगत शृणुताम इमग्गुहवाम् एदं बर्हिर्निखीदत उपायामगृहीतोऽसि विश्वेभ्यस्तवा देवेभ्य एखते जो निर्विश्वेभ्यस्तवा देवेभ्यः इन्द्रमरुतव इह पाहि सोमञ्जथा शार्जाते अपि बहासुतस्य तव प्राणीति तव शूरशर्मन्ना विवासन्ति कवयः सुयज्ञाः उपायामगृहीतोऽसीन्द्रायतवा मारुतवत एखते जोनिरिन्द्रायतवा मारुतवते मारुतवन्तां रेखाभां पावृधानमकवारिन्दिव्यगुंशासमिन्द्रां विषवासाहमवसे नूतनायोग्रगुंसहोदामिहदग्गुंहुवेम उपायामगृहीतोऽसीन्द्रायतवा मारुतवत एखते जो निरेन्द्रायतवा मारुतवते उपायामगृहीतोऽसि मारुतान्तवौजसे सजोखा इन्द्रसगणो मारुद्भिः सोमां पिबभृतरः शूरविद्वान् जाहि शत्रूरपमृधो नुदस्वाथा भयं कृणोहि विषवतो नः उपायामगृहीतोऽसीन्द्रायतवा मारुतवत एखते जोनिरिन्द्रायतवा मारुतवते मारुतवां इन्द्रभ्रेखाभूरणाय पिबा सोममनुखवधां मदाय आसिञ्च सवजठरे मधव ऊर्मेन्तवग्गो राजासि प्रतिपत्सुतानाम्। उपायामग्रेहि तोसीन्द्रायतवा मारुतवाता एखाते जोनिरिन्द्रायतवा मारुतवाते महा इन्द्रोन्द्रेवदाचारेखाणि परा उतद्विबारेहा अमीनाः साहोभिः अस्मद्र्यग्वावृधेभिर्जायोरुः प्रेथुः सुक्रेताः कर्तृभिर्भूता उपायामगृहीतोऽसि महेन्द्रायतवै खाते जो निर्महेन्द्रायतवा महा इन्द्रो ज ओजसा पर्जन्यो वृष्टिमा इव स्तोमैर्वत्ससि यब्बावृधे उपायामगृहीतोऽसि महेन्द्रायतवै खाते जो निर्महेन्द्रायतवा उदुतियञ्जातवेदसां देवां वहन्ति केतवः दृशे विषवाय सूर्जग्मुसवाः चित्रान् देवानामुदगादनीकां चक्षुर्मितरसि यवरुणस्याग्नेः आपराद्या वा पृथिवी अन्तरिक्षग्गो सूर्य आत्मा जगतस्तस्थुखश्च स्वाहा अग्नेनाय सुपथाराये असमान् विषवानि देववायुना निर्विदवान् जूयोध्यसमज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम स्वाहा आयान्नो अग्निर्बालिवसक्रेणोत्तवायां रेधाः पुरा एतु पराभिन्दन्न आयां वाजाञ्जयतु वाजसाता वायज्ञो शत्रूञ्जयतु जर्हरेखाणाः स्वाहा रूपेण वो रूपमभ्यागान्तुथो वो विषवावेदाविभजतु रेतस्य पथा प्रेतचन्द्र दक्षिणा विश्वाहा पश्यव्यन्तरिक्षाञ्जातस्वसादस्यैः ब्राह्मणमद्यभिधेयां पितृमन्तं पैतृमत्यां रेखिमारेखे सुधातु दक्षिणाम् अस्मद्राता देवतरा गच्छात् परदातारमाविशत अग्नाये त्वा मह्यां वरुणो ददातु सोम्रेतत्वमशीयायुर्दातर एधिमायो मह्यां प्रातिग्रहीतरे रुद्राय तवा मह्यां वरुणो ददातु सोम्रेतत्वमशीयपराणो दातर एधिवायो मह्यां प्रातिग्रहीतरे बृहस्पतये त्वा मह्यां वरुणो ददातु सोम्रेतत्वमशीयतवग्दातर एधिमायो मह्यां ग्रहीतरे जमाय त्वा मह्यां वरुणो ददातु सोम्रेतत्वमशीयहायो दातर एधिवायो मह्यां प्रातिग्रहीतरे कोदात् कसमा अदात् कामोदात् कामाया दात कामो दाता कामः प्रतिग्रहीता कामैतत्ते।